करावलम्बस्तोत्रम्। श्रीमत्पयोनिधिनिकेतनचक्रपाणि भोगीन्द्रभोगमणिराजितपुण्यमूर्ते योगेश शाश्वतशरण्यभवाब्धिपोत लक्ष्मी नृसिंह मम देहि करावलम्बम्। ब्रह्मेन्द्ररुद्रमरुदर्ककिरीटकोटि सङ्घट्टिताङ्घ्रिकमलामलकान्तिकान्त लक्ष्मीलसत्कुचसरोरुहराजहंस लक्ष्मी नृसिंह मम देहि करावलम्बम्। संसारदावदहनाकरभीकरोरो ज्वालावलीभिरतिदग्धतनूरुहस्य त्वत्पादपद्मसरसीरुहमागतस्य लक्ष्मी नृसिंह मम देहि करावलम्बम्। संसारजालपतितस्य जगन्निवास सर्वेन्द्रियार्थबडिसाग्रजुषोपमस्य प्रोत्कम्पितप्रचुरतालुकमस्तकस्य लक्ष्मी नृसिंह मम देहि करावलम्बम्। संसारकोपमतिघोरमगाधमूलम् सम्प्राप्य दुःखशतसर्पसमाकुलस्य दीनस्य देवकृपया पदमागतस्य लक्ष्मी नृसिंह मम देहि करावलम्बम्। संसारभीकरकरीन्द्रकराभिघात निष्पीड्यमानवपुष सकलार्तिनाश प्राणप्रयाणभवभीतिसमाकुलस्य लक्ष्मी नृसिंह मम देहि करावलम्बम्। संसारसर्पविषदग्धमहोग्रतीव्र दंष्ट्राग्रकोटिपरिदष्टविनष्टमूर्तेः नागारिवाहनसुधाब्धिनिवाससौरे लक्ष्मी नृसिंह मम देहि करावलम्बम्। संसारवृक्षमघबीजमनन्तकर्म शाखायुतं करणपत्रमनङ्गपुष्पम् आरोह्य दुःखफलितं पततो दयालो लक्ष्मी नृसिंह मम देहि करावलम्बम्। संसारसागरविशालकरालकाल नक्रग्रहग्रसितनिग्रहविग्रहस्य व्यग्रस्य रागनिचयोर्मिनिपीडितस्य लक्ष्मी नृसिंह मम देहि करावलम्बम्। संसारसागरनिमज्जनमोह्यमानं दीनं विलोकय विभो करुणानिधे मां प्रह्लादखेदपरिहारपरावतार लक्ष्मी नृसिंह मम देहि करावलम्बम्। संसारघोरगहने चरतो मुरारी मारोग्रभीकरमृगप्रचुरातितस्य आत्तस्य मत्सरनिदाघसुदुःखितस्य। लक्ष्मीपते कमलनाभ सुरेश विष्णो। यज्ञेश यज्ञमधुसूदन विश्वरूप। ब्रह्मण्य केशव जनार्दन वासुदेव। लक्ष्मी नृसिंह मम देहि करावलम्बम्। एकेन चक्रमपरेण करेण शङ्ख। मन्येन सिन्धुतनयामवलम्ब्य तिष्ठन्। वामेतरेण वरदाभयपद्मचिह्नम्। लक्ष्मी नृसिंह मम देहि करावलम्बम्। अन्धस्य मे हृतविवेकमहाधनस्य। चोरैर्महाबलिभिरिन्द्रियनामधेयैः। मोहान्धकारकुहरे विनिपातितस्य। लक्ष्मी नृसिंह मम देहि करावलम्बम्। प्रह्लाद नारद पराशर पुण्डरीक। व्यासादि भागवत पुङ्गव हृन्निवास। भक्तानुरक्त परिपालन पारिजात। लक्ष्मी नृसिंह मम देहि करावलम्बम्। लक्ष्मी नृसिंह चरणाब्जमधोव्रतेन। स्तोत्रं कृतं शुभकरं भुवि शङ्करेण। एतत् पठन्ति मनुजा हरिभक्तियुक्ता। स्ते यान्ति तत्पदसरोजमखण्डरूपम्। इति श्रीमत्परमहंस परिव्राजकाचार्य श्रीमच्छङ्कराचार्य विरचितं श्रीलक्ष्मी नृसिंह करावलम्बस्तोत्रम्। श्रीलक्ष्मी नृसिंह सहस्रनामस्तोत्रम्। ॐ नमो नारसिंहाय वज्रदंष्ट्राय वज्रिणे। वज्रदेहाय वज्राय नमो वज्रनखाय च। वासुदेवाय वन्द्याय वरदाय वरात्मने। वरदाभयहस्ताय वराय वररूपिणे। वरेण्याय वरिष्ठाय श्रीवराय नमो नमः। प्रह्लादवरदायैव प्रत्यक्षवरदाय च। परात्परपरेशाय पवित्राय पिनाकिने। पावनाय प्रसन्नाय पाशिने पापहारिणे। पुरुष्टुताय पुण्याय पुरुहूताय ते नमः। तत्पुरुषाय तथ्याय पुराणपुरुषाय च। पुरोधसे पूर्वजाय पुष्कराक्षाय ते नमः। पुष्पहासाय हासाय महाहासाय शाङ्गिणे। सिंहाय सिंहराजाय जगद्वश्याय ते नमः। अट्टहासाय रोषाय जलवासाय ते नमः। भूतावासाय भूसाय श्रीनिवासाय खट्किने। खट्कजिह्वाय सिंहाय खट्कवासाय ते नमः। नमो मूलाधिवासाय धर्मवासाय धन्विने। धनञ्जयाय धन्याय नमो मृत्युञ्जयाय च। शुभं जयाय सूत्राय नमः शत्रुञ्जयाय च। निरञ्जनाय नीराय निर्गुणाय गुणाय च। निष्प्रपञ्चाय निर्वाणप्रदाय निबिडाय च। निरालम्बाय नीलाय निष्कलाय कलाय च। निमेषाय निबन्धाय निमेषगमनाय च। निर्द्वन्द्वाय निरासाय निश्चयाय निराय च। निर्मलाय निबन्धाय निर्मोहाय निराकृते। नमो नित्याय सत्याय सत्कर्मनिरताय च। सत्यध्वजाय मुञ्जाय मुञ्जकेशाय केशिने। हरीशाय च शेषाय गुणाकेशाय वै नमः। सुकेशायोध्वकेशाय केशिसंहारकाय च। जलेशाय स्थलेशाय पद्मेशायोग्ररूपिणे। कुशेशयाय कूलाय केशवाय नमो नमः। सूक्तिकर्णाय सूक्ताय रक्तजिह्वाय रागिणे। दीप्तरूपाय दीप्ताय प्रदीप्ताय प्रलोभिने। प्रच्छिन्नाय प्रबोधाय प्रभवे विभवे नमः। प्रभञ्जनाय पान्थाय प्रमाया प्रमिताय च। प्रकाशाय प्रतापाय प्रज्वलायोज्ज्वलाय च। ज्वालामालास्वरूपाय ज्वलज्जिह्वाय ज्वालिने। महोज्ज्वलाय कालाय कालमूर्तिधराय च। कालान्तकाय कल्पाय कलनाय कृते नमः। कालचक्राय शक्राय वशचक्राय चक्रिणे। अक्रूराय कृतान्ताय विक्रमाय क्रमाय च। कृत्तिने कृत्तिवासाय कृतज्ञाय कृतात्मने। संक्रमाय च क्रुद्धाय क्रान्तलोकत्रयाय च। अरूपाय स्वरूपाय हरये परमात्मने। अजयायादिदेवाय अक्षयाय क्षयाय च। अघोराय सुघोराय घोरघोरतराय च। नमोऽस्त्वघोरवीर्याय लसद्घोराय ते नमः। घोराध्यक्षाय दक्षाय दक्षिणार्याय शम्भवे। अमोघाय गुणौघाय अनघाय घहारिणे। मेघनादाय नादाय तुभ्यं मेघात्मने नमः। मेघवाहनरूपाय मेघश्यामाय मालिने। व्यालयज्ञोपवीताय व्याघ्रदेहाय वै नमः। व्याघ्रपादाय च व्याघ्रकर्मिणे व्यापकाय च। विकटास्याय वीराय विष्टरस्रवसे नमः। विकीर्णनखदंष्ट्राय नखदंष्ट्रायुधाय च। विश्वक्सेनाय सेनाय विह्वलाय बलाय च। विरूपाक्षाय वीराय विशेषाक्षाय साक्षिणे। वीतशोकाय विस्तीर्णवदनाय नमो नमः। विधानाय विधेयाय विजयाय जयाय च। विबुधाय विभावाय नमो विश्वम्भराय च। वीतरागाय विप्राय विटङ्कनयनाय च। विपुलाय विनीताय विश्वयोने नमो नमः। विडम्बनाय वित्ताय विश्रुताय वियोनये। विह्वलाय विवादाय नमो व्याहृतये नमः। विलासाय विकल्पाय महाकल्पाय ते नमः। बहुकल्पाय कल्पाय कल्पातीताय शिल्पिने। कल्पनाय स्वरूपाय फलितल्पाय वै नमः। तटित्प्रभाय ताक्ष्याय तरुणाय तरस्विने। तपनाय तरक्षाय तापत्रयहराय च। तारकाय तमोज्ञाय तत्त्वाय च तपस्विने। तक्षकाय तनुत्राय तटिने तरलाय च। शतरूपाय शान्ताय शतधाराय ते नमः। शतपत्राय ताक्षाय स्थितये शतमूर्तये। शतक्रतुस्वरूपाय शाश्वताय शतात्मने। नमः सहस्रशिरसे सहस्रवदनाय च। सहस्राक्षाय देवाय दिशश्रोत्राय ते नमः। नमः सहस्रजिह्वाय महाजिह्वाय ते नमः। सहस्रनामधेयाय सहस्राक्षिधराय च। सहस्रबाहवे तुभ्यं सहस्रचरणाय च। सहस्रार्कप्रकाशाय सहस्रायुधधारिणे। नमः स्थूलाय सूक्ष्माय ससूक्ष्माय नमो नमः। सुक्षुण्णाय सुभिक्षाय सूर्याध्यक्षाय सौरिणे। धर्माध्यक्षाय धर्माय लोकाध्यक्षाय वै नमः। गजाध्यक्षाय शिक्षाय विपक्षक्षयमूर्तये। कालाध्यक्षाय तीक्ष्णाय मूलाध्यक्षाय ते नमः। अधोक्षजाय मित्राय सुमित्रवरुणाय च। शत्रुघ्नाय विघ्नाय विघ्नकोटिहराय च। रक्षोज्ञाय तमोज्ञाय भूतज्ञाय नमो नमः। भूतपालाय भूताय भूतावासाय भूतिने। भूतवेतालघाताय भूताधिपतये नमः। भूतग्रहविनाशाय भूतसंयमते नमः। महाभूताय भृगवे सर्वभूतात्मने नमः। सर्वारिष्टविनाशाय सर्वसम्पत्कराय च। सर्वाधाराय सर्वाय सर्वात्तिहरये नमः। सर्वदुःखप्रशान्ताय सर्वसौभाग्यदायिने। सर्वज्ञायाप्यनन्ताय सर्वशक्तिधराय च। सर्वैश्वर्यप्रदात्रे च सर्वकार्यविधायिने। सर्वज्वरविनाशाय सर्वरोगापहारिणे। सर्वाभिचारहन्त्रे च सर्वैश्वर्यविधायिने। पिङ्गाक्षायैकशृङ्गारद्विशृङ्गाय मरीचये। बहुशृङ्गाय लिङ्गाय महाशृङ्गाय ते नमः। माङ्गल्याय मनोज्ञाय मन्तव्याय महात्मने। महादेवाय देवाय मातुलिङ्गधराय च। महामाया प्रसूताय प्रस्तुताय च मायिने। अनन्तानन्तरूपाय मायिने जलशायिने। महोदराय मन्दाय मददाय मदाय च। मधुकैटभहन्त्रे च माधवाय मुरारये। महावीर्याय धैर्याय चित्रवीर्याय ते नमः। चित्रकूर्माय चित्राय नमस्ते चित्रभानवे। मायातीताय मायाय महावीराय ते नमः। महातेजाय बीजाय तेजोधाम्ने च बीजिने। तेजोमय नृसिंहाय नमस्ते चित्रभानवे। महादंष्ट्राय तुष्टाय नमः पुष्टिकराय च। शिपिविष्टाय हृष्टाय पुष्टाय परमेष्ठिने। विशिष्टाय च शिष्टाय गरिष्ठाय इष्टदायिने। नमो ज्येष्ठाय श्रेष्ठाय तुष्टायामिततेजसे। अष्टाङ्गन्यस्तरूपाय सर्वदुष्टान्तकाय च। वैकुण्ठाय विकुण्ठाय केशिकण्ठाय ते नमः। कण्ठीरवाय लुण्ठाय निःशठाय हठाय च। सत्त्वोद्रिक्ताय रुद्राय रुक्यजुस्सामगाय च। ऋतुध्वजाय वज्राय मन्त्रराजाय मन्त्रिणे। त्रिनेत्राय त्रिवर्गाय त्रिधाम्ने च त्रिशूलिने। त्रिकालज्ञानरूपाय त्रिदेहाय त्रिधात्मने। नमस्त्रिमूर्तिविद्याय त्रितत्त्वज्ञानिने नमः। अक्षोभ्याय निरुद्धाय अप्रमेयाय भानवे। अमृताय अनन्ताय अमितायामितौजसे। अपमृत्युविनाशाय अपस्मारविघातिने। अन्नदायान्नरूपाय अन्नायान्नभुजे नमः। नाद्याय निरवध्याय विद्यायाद्भुतकर्मणे। सद्योजाताय संघाय वैद्युताय नमो नमः। अध्वातीताय सत्त्वाय वागतीताय वाग्मिने। वागीश्वराय गोपाय गोहिताय गवापते। गन्धर्वाय गभीराय गज्जितायोचिताय च। पज्जन्याय प्रबुद्धाय प्रधानपुरुषाय च। पद्माभाय सुनाभाय पद्मनाभाय मानिने। पद्मनेत्राय पद्माय पद्मायाः पतये नमः। पद्मोदराय पूताय पद्मकल्पोद्भवाय च। नमो हृत्पद्मवासाय भूतद्मोद्धरणाय च। शब्दब्रह्मस्वरूपाय ब्रह्मरूपधराय च। ब्रह्मणे ब्रह्मरूपाय पद्मनेत्राय ते नमः। ब्रह्मदाय ब्रह्मणाय ब्रह्म ब्रह्मात्मने नमः। सुब्रह्मण्याय देवाय ब्रह्मण्याय त्रिवेदिने। परब्रह्मस्वरूपाय पञ्चब्रह्मात्मने नमः। नमस्ते ब्रह्मशिरसे तथा स्वशिरसे नमः। अथर्वशिरसे नित्यमसनिप्रमिताय च। नमस्ते तीक्ष्णदंष्ट्राय लोलाय ललिताय च। लावण्याय लवित्राय नमस्ते भासकाय च। लक्ष्मणज्ञाय लक्ष्याय लक्षणाय नमो नमः। लसद्दीप्ताय लिप्ताय विष्णवे प्रभविष्णवे। वृष्णिमूलाय कृष्णाय श्रीमहाविष्णवे नमः। पश्यामि त्वां महासिंहं हारिणं वनमालिनं किरीटिनं कुण्डलिनं सर्वाङ्गं सर्वतोमुखम्। सर्वतः पाणिपादोरः सर्वतोक्षिशिरोमुखम्। सर्वेश्वरं सदा तुष्टं समर्थं समरप्रियं। बहुयोजनविस्तीर्णं बहुयोजनमायतं। बहुयोजनहस्ताङ्घ्रिं बहुयोजननासिकं। महारूपं महावक्त्रं महादंष्ट्रं महाभुजं। महानादं महारौद्रं महाकायं महाबलम्। आनाभे ब्रह्मणो रूपमागलाद्वैष्णवं तथा। आशीर्षाद्रुद्रमीशानं तदग्रे सर्वतः शिवम्। नमोऽस्तु नारायण नारसिंह नमोऽस्तु नारायण वीरसिंह। नमोऽस्तु नारायण क्रूरसिंह नमोऽस्तु नारायण दिव्यसिंह। नमोऽस्तु नारायण व्याघ्रसिंह नमोऽस्तु नारायण पुच्छसिंह। नमोऽस्तु नारायण पूर्णसिंह नमोऽस्तु नारायण रौद्रसिंह। नमो नमो भीषणभद्रसिंह नमो नमो विह्वलनेत्रसिंह। नमो नमो बृंहितभूतसिंह नमो नमो निर्मलचित्रसिंह। नमो नमो निश्चितकालसिंह नमो नमः कल्पितकल्पसिंह। नमो नमो कामदकामसिंह नमो नमस्ते भुवनैकसिंह। भविष्णुस्त्वं सहिष्णुस्त्वं भ्राहिष्णुचिष्णुरेव च। पृथिवीमन्तरिक्षं त्वं पर्वतारण्यमेव च। कलाकाविलिप्तस्वं मुहूर्तप्रहरादिकम्। अहोरात्रं त्रिसन्ध्या च पक्षमासत्तु वत्सराः। युगादिर्युगभेदस्त्वं संयुगो युगसन्धयः। नित्यं नैमित्तिकं दैनं महाप्रलयमेव च। करणं कारणं कर्ता भर्ता हर्ता त्वमीश्वरः। सत्कर्ता सत्कृतिर्गोप्ता सच्चिदानन्दविग्रहः। प्राणस्त्वं प्राणिनां प्रत्यगात्मा त्वं सर्वदेहिनां। सुज्योतिस्त्वं परं ज्योतिरात्मज्योतिः सनातनः। ज्योतिर्लोकस्वरूपस्त्वं ज्ञो ज्योतिर्ज्योतिषां पतिः। स्वाहाकारः स्वधाकारो वषट्कारः कृपाकरः। हन्तकारो निराकारो वेगाकारश्च शङ्करः। अकारादिहकारान्त ओङ्कारो लोककारकः। एकात्मा त्वमनेकात्मा चतुरात्मा चतुर्भुजः। चतुर्मूर्तिश्चतुर्दंष्ट्रश्चतुर्वेदमयोत्तमः। लोकप्रियो लोकगुरुर्लोकेशो लोकनायकः। लोकसाक्षी लोकपतिर्लोकात्मा लोकलोचनः। लोकाधारो बृहल्लोको लोकालोकमयो विभुः। लोककर्ता विश्वकर्ता कृतावत्तः कृतागमः। अनादिस्त्वमनन्तस्त्वमभूतो भूतविग्रहः। स्तुतिस्तुत्यस्तव प्रीतस्तोतानेतानि यामकः। त्वं गतिस्त्वं मतिर्मह्यं पिता माता गुरुः सखा। सुहृदश्चात्मरूपस्त्वं त्वां विना नास्ति मे गतिः। नमस्ते मन्त्ररूपाय अस्त्ररूपाय ते नमः। बहुरूपाय रूपाय पञ्चरूपधराय च। भद्ररूपाय रूढाय योगरूपाय योगिने। समरूपाय योगाय योगपीठस्थिताय च। योगगम्याय सौम्याय ध्यानगम्याय ध्यायिने। ध्येयगम्याय धाम्ने च धामाधिपतये नमः। धराधराय धर्माय धारणाभिरताय च। नमो धात्रे च सन्धात्रे विधात्रे च धराय च। दामोदराय दान्ताय दानवान्तकराय च। नमः संसारवैद्याय भेषजाय नमो नमः। क्षीरद्वीपनिवासाय। ध्वजाय सीताय वाताय प्रमिताय च सारस्वताय संसारनाशनाय क्षमालिने असिचर्मधरायैव षट्कर्मनिरताय च सुशर्मणे मन्मथाय नमो वर्माय वर्मिणे करिचर्मवसानाय करालवदनाय च कवये पद्मगर्भाय भूतगर्भघृणानिधे ब्रह्मगर्भाय गर्भाय बृहद्गर्भाय धूचटे नमस्ते विश्वगर्भाय श्रीगर्भाय जितारये नमो हिरण्यगर्भाय हिरण्यकवचाय च हिरण्यवर्णदेहाय हिरण्याक्षविनाशिने हिरण्यकशिपोर्हन्त्रे हिरण्यनयनाय च हिरण्यरेतसे तुभ्यं हिरण्यवदनाय च नमो हिरण्यशृङ्गाय निःशृङ्गाय च शृङ्गिणे भैरवाय सुकेशाय भीषणायान्त्रमालिने चण्डाय रुण्डमालाय नमो दण्डधराय च अखण्डतत्त्वरूपाय कमण्डलुधराय च नमस्ते खण्डसिंहाय सत्यसिंहाय ते नमः नमस्ते श्वेतसिंहाय पीतसिंहाय ते नमः नीलसिंहाय नीलाय रक्तसिंहाय ते नमः नमो हारिद्रसिंहाय धूम्रसिंहाय ते नमः मूलसिंहाय मूलाय बृहत्सिंहाय ते नमः पातालस्थितसिंहाय नमः पर्वतवासिने नमो जलस्थसिंहाय अन्तरिक्षस्थिताय च कालाग्निरुद्रसिंहाय चण्डसिंहाय ते नमः अनन्तसिंहसिंहाय अनन्तगतये नमः नमो विचित्रसिंहाय बहुसिंहस्वरूपिणे अभयङ्करसिंहाय नरसिंहाय ते नमः नमोऽस्तु सिंहराजाय नारसिंहाय ते नमः सप्ताब्धिमेकलायैव सत्यसत्यस्वरूपिणे सप्तलोकान्तरस्थाय सप्तस्वरमयाय च सप्ताचेरूपदंष्ट्राय सप्ताश्वरथरूपिणे सप्तवायुस्वरूपाय सप्तच्छन्दोमयाय च स्वच्छाय स्वच्छरूपाय स्वच्छन्दाय च ते नमः श्रीवत्साय सुवेशाय श्रुतये श्रुतिमूर्तये शुचिस्रवाय शूराय सुप्रभाय सुधन्विने शुभ्राय सुरनाथाय सुप्रभाय शुभाय च सुदर्शनाय सूक्ष्माय निरुक्ताय नमो नमः सुप्रभाय स्वभावाय भवाय विभवाय च सुशाखाय विशाखाय सुमुखाय मुखाय च सुनखाय सुदंष्ट्राय सुरथाय सुधाय च साङ्ख्याय सुरमुख्याय प्रख्याताय प्रभाय च नमः खट्वाङ्गहस्ताय खेटमुत्करपाणये खगेन्द्राय मृगेन्द्राय नागेन्द्राय धृणाय च नागकेयूरहाराय नागेन्द्राय घमर्दिने नदीवासाय नज्ञाय नानारूपधराय च नागेश्वराय नागाय नमिताय नराय च नागान्तकरथायैव नरनारायणाय च नमो मत्स्वस्वरूपाय कच्छपाय नमो नमः नमो यज्ञवराहाय नरसिंहाय ते नमः विक्रमाक्रान्तलोकाय वामनाय महोजसे नमो भार्गवरामाय रावणान्तकराय च नमस्ते बलरामाय कंसप्रध्वंसकारिणे बुद्धाय बुद्धरूपाय तीक्ष्णरूपाय कल्किने आत्रेयायाग्निनेत्राय कपिलाय द्विजाय च क्षेत्राय पशुपालाय पशुवक्त्राय ते नमः गृहस्थाय वनस्थाय यतये ब्रह्मचारिणे स्वर्गापवर्गदात्रे च तद्भोत्रे च मुमुक्षवे शालग्रामनिवासाय क्षीराब्धिशयनाय च श्रीशैलात्रिनिवासाय शिलावासाय ते नमः योगिहृत्पद्मवासाय महाहासाय ते नमः गुहावासाय गुह्याय गुप्ताय गुरवे नमः नमो मूलाधिवासाय नीलवस्त्रधराय च पीतवस्त्राय शस्त्राय रक्तवस्त्रधराय च रक्तमालाविभूषाय रक्तगन्धानुलेपिने धुरंधराय धूर्ताय धुर्धराय धराय च। दुर्मदाय दुरन्ताय दुर्धराय नमो नमः। दुर्निरीक्ष्याय निष्ठाय दुर्दशाय द्रुमाय च। दुर्भेदाय दुरासाय दुर्लभाय नमो नमः। दृप्ताय दृप्तवक्त्राय अतृप्तनयनाय च। उन्मत्ताय प्रमुत्ताय नमो दैत्यारये नमः। रसज्ञाय रसेशाय आरक्तरसनाय च। पथ्याय परितोषाय रथ्याय रसिकाय च। ऊर्ध्वकेशोर्ध्वरूपाय नमस्ते चोर्ध्वरेतसे। ऊर्ध्वसिंहाय सिंहाय नमस्ते चोर्ध्वबाहवे। परप्रध्वंसकायैव शङ्खचक्रधराय च। गदापद्मधरायैव पञ्चबाणधराय च। कामेश्वराय कामाय कामपालाय कामिने। नमः कामविहाराय कामरूपधराय च। सोमसूर्याग्निनेत्राय सोमपाय नमो नमः। नमः सोमाय वामाय वामदेवाय ते नमः। सामस्वनाय सौम्याय भक्तिगम्याय वै नमः। कूष्माण्डगणनाथाय सर्वश्रेयस्कराय च। भीष्माय भीषदायैव भीमविक्रमणाय च। मृगग्रीवाय जीवाय जितायाजितकारिणे। जटिने च मदज्ञाय नमस्ते जातवेदसे। जपाकुसुमवर्णाय जप्याय जपिताय च। जरायुजायाण्डजाय स्वेदजायोब्धिजाय च। जनार्दनाय रामाय जाह्नवीजनकाय च। जराजन्मादिदूराय प्रद्युम्नाय प्रमोदिने। जिह्वारौद्राय रुद्राय वीरभद्राय ते नमः। चिद्रूपाय समुद्राय कद्रुद्राय प्रचेतसे। इन्द्रियायेन्द्रियज्ञाय नमोऽस्त्विन्द्रानुजाय च। अतीन्द्रियाय साराय इन्दिरापतये नमः। ईशानाय च ईट्याय ईशिताय इनाय च। व्योमात्मने च व्योम्ने च नमस्ते व्योमकेशिने। व्योमधाराय च व्योमवक्त्रायासुरघातिने। नमस्ते व्योमदंष्ट्राय व्योमवासाय ते नमः। सुकुमाराय रामाय शुभाचाराय वै नमः। विश्वाय विश्वरूपाय नमो विश्वात्मकाय च। ज्ञानात्मकाय ज्ञानाय विश्वेशाय परात्मने। एकात्मने नमस्तुभ्यं नमस्ते द्वादशात्मने। चतुर्विंशतिरूपाय पञ्चविंशतिमूर्तये। षड्विंशकात्मने नित्यं सप्तविंशतिकात्मने। धर्मार्थकाममोक्षाय विरक्ताय नमो नमः। भावशुद्धाय सिद्धाय साध्याय सरभाय च। प्रबोधाय सुबोधाय नमो बुद्धिप्रियाय च। स्निग्धाय च विदग्धाय मुग्धाय मुनये नमः। प्रियं वदाय श्रव्याय श्रुक्रुवाय श्रिताय च। गृहेशाय महेशाय ब्रह्मेशाय नमो नमः। श्रीधराय सुतीर्थाय हयग्रीवाय ते नमः। उग्राय उग्रवेगाय उग्रकर्मरताय च। उग्रनेत्राय व्यग्राय समग्रगुणशालिने। बालग्रहविनाशाय पिशाचग्रहघातिने। दुष्टग्रहनिहन्त्रे च निग्रहानुग्रहाय च। वृषध्वजाय वृष्ण्याय वृषाय वृषभाय च। उग्रश्रवाय शान्ताय नमः श्रुतिधराय च। नमस्ते देवदेवेश नमस्ते मधुसूदन। नमस्ते पुण्डरीकाक्ष नमस्ते दुरितक्षय। नमस्ते करुणासिन्धो नमस्ते समितिं जय। नमस्ते नरसिंहाय नमस्ते गरुडध्वज। यज्ञनेत्र नमस्तेस्तु कालध्वज जयध्वज। अग्निनेत्र नमस्तेस्तु नमस्ते ह्यमरप्रिय। महानेत्र नमस्तेस्तु नमस्ते भक्तवत्सल। धर्मनेत्र नमस्तेस्तु नमस्ते करुणाकर। पुण्यनेत्र नमस्तेस्तु नमस्ते भीष्टदायक। नमो नमस्ते जय सिंहरूपा नमो नमस्ते नरसिंहरूपा। नमो नमस्ते रणसिंहरूपा नमो नमस्ते नरसिंहरूपा। इति श्री नृसिंहपुराणे नृसिंहप्रादुर्भावे श्रीमद्दिव्यलक्ष्मी। श्रीनृसिंहसहस्रनामस्य।